नृणाम् अभंगुरतनुत्विषाम् बलयिता शतैर्विद्युताम् कलिंदगिरि नंदिनी तटसुरद्रुमालंबिनी मदीयमति कुंबिनी भवतु कापि कादंबिनी। गत सप्ताहे विचारितं यत् रसगंगाधरस्य प्रथमानने उत्तमोत्तम काव्यस्य प्रकरणे निशेषच्युतचन्दनम् इति यत् पद्यं वर्तते तस्य अप्पय दीक्षितेन कीदृशं व्याख्यानं कृतम्। अस्य व्याख्यानस्य पंडितराजेन निराकरणं कथं क्रियते इत्यपि किंचित् पूर्वम् उक्तम्। उत्तमोत्तम काव्यस्य अर्थात ध्वनि काव्यस्य उदाहरणम् अस्ति। अत्र नायिकायाः स्तनतटादौ चन्दनच्यवनादि यत् वर्तते तस्य सम्बन्धः केवलेन संभोगेनैव वर्तते इति अप्पय दीक्षितः प्रोक्तवान्। चन्दनच्यवनादीनि संभोगस्य व्यंजकानि सन्ति इति आलंकारिक सिद्धान्तः वर्तते, किन्तु अप्पय दीक्षितेन चन्दनच्यवनादीनां साधारण्यं न उक्तम्, असाधारण्यम् एव प्रतिपादितम्। तो यदि चन्दनच्यवनादीनि संभोगेनैव प्रतिबद्धानि भवन्ति, असाधारणानि भवन्ति, तदा तेषु व्यंजकत्वं न सिद्ध्यति। आलंकारिकानां सिद्धान्तः वर्तते यत् व्यंजकं साधारणम् एव भवति, न तु असाधारणम्। अत्र पंडितराजेन काव्यप्रकाशस्य पंचमोल्लासस्य वाक्यानि उद्धृतानि। यत्र मम्मटः स्वयमेव उक्तवान् यदत्र यानि चन्दनच्यवनादीनि कार्याणि सन्ति तानि कारणान्तरतः अपि भवन्ति, स्नानेनापि सम्भवन्ति। अतः चन्दनच्यवनादीनां साधारण्यम् अस्ति। तो साधारण्यं यत् वर्तते तद व्यंजनायाः अनुकूलं भवति, असाधारण्यं तु व्यंजनायाः प्रतिकूलं भवति, अपि तु अनुमानस्य अनुकूलं भवति। तो एतावत् यावत् अभवत् यत् तथा हि पंचमोल्लासे निःशेषेत्यादौ गमकतया यानि चन्दनच्यवनादीनि उपात्तानि तानि कारणान्तरतः अपि स्नानरूपकारणादपि भवन्ति। यतश्च अत्रैव स्नानकार्यत्वेन उपात्तानि नोपभोग एव प्रतिबद्धानि इति अनैकान्तिकानि सन्ति।
इति काव्य प्रकाश कृता उक्तम। तत्र अग्रिमा पंक्तिः अस्ति, तत्रैव काव्य प्रकाशे भ्रमधार्मिक विश्वस्तः इति पद्ये अनुमानं स्वीकुर्वतः व्यक्ति विवेककारस्य मतं प्रत्याचक्षाणः मम्मटः व्यंजकस्य साधारण्यमेव प्रतिपादितवान्। भ्रमधार्मिक विश्वस्तः अस्य पद्यस्य विषयेपि गत सप्ताहे चर्चा जाता। अत्र व्यक्ति विवेककारः कथयति यत् गोदावरी तटे भीरुभ्रमणस्य अभावः अनुमीयते। तत्र हेतुः अस्ति सिंहोपलब्धिः। गोदावरी तटं भीरुभ्रमणाभाववत् अथवा भीरुभ्रमणायोग्यं वर्तते सिंहवत्वात्। तो सिंहरूपेण हेतुना अत्र गोदावरी तटे भीरु धार्मिक भ्रमणस्य अभावः अनुमितः भवति इति व्यक्ति विवेककारः उक्तवान्। किन्तु मम्मटेन उक्तं यत् भयकारणं यः वर्तते सिंहः स भ्रमणाभावस्य अनुमापकः न भवितुम् अर्हति। यतोहि स व्यभिचरितः अस्ति। सिंहस्य सम्बन्धः भ्रमणेनापि संभवति, भ्रमणाभावेनापि संभवति। यतोहि भीरुः अपि यदि कश्चित् पुरुषः भवति तदा सिंहसत्त्वेपि कदाचित् तादृशे स्थाने भ्रमति। यदि तस्य प्रियां प्रति अनुरागः भवति अथवा निधिलाभस्य संभावना भवति तदा भ्रमति। अतः सिंहसद्भावः व्यभिचरितः अस्ति। तो व्यभिचारिणा हेतुना अनुमानं न भवति। एवं सिंहसद्भावः यः तत्र वर्तते सः असिद्धः अस्ति। धार्मिकः पुंश्चल्या उच्यते यत् गोदावरी तटे सिंहः वर्तते। धार्मिकेन प्रत्यक्ष प्रमाणेन सिंहः तत्र न दृष्टः, नापि अनुमानेन निश्चितः अस्ति यदत्र सिंहः वर्तते। केवलेन पुंश्चल्याः वचनेन तत्र ज्ञायते यदत्र सिंहः वर्तते। पुंश्चल्याः वचनं यदस्ति तत्प्रमाणं नास्ति। यतोहि आप्तस्य वाक्यं प्रमाणं भवति। तो पुंश्चली आप्ता नास्ति
आप्तत्वं तत्र नास्ति। आप्तस्येव पुरुषस्य वचनं प्रमाणं भवति। आप्तः पुरुषः स भवति यः कस्यचित् पदार्थस्य सम्यग् रूपेण ज्ञानं भवति। यः पुरुषः कञ्चित् पदार्थं सम्यक् रूपेण जानाति किंच रागादिवशात् कदाचिदपि मिथ्या न वदति। पुंसली या वर्तते सा तु रागवती वर्तते, कामुकी वर्तते। अतः एतस्याः वचनं प्रमाणं नास्ति। अतः सिंहोपलब्धिः तत्र केनापि प्रमाणेन सिद्धा नास्ति। अतः सिंहः तत्र असिद्धः हेतुः वर्तते। गोदावरी तटरूपे पक्षे सिंहस्य सद्भावः केनापि प्रमाणेन निश्चितः नास्ति। यदा साधनं केनापि प्रमाणेन पक्षे निश्चितं भवति तदैव तत्र अनुमानं संभवति। यथा चक्षुषा प्रत्यक्षेण प्रमाणेन धूमः दृष्टः भवति, धूमस्य सत्ता यदा पर्वते ज्ञाता भवति तदैव धूमसद्भावेन पर्वते वह्नेः अनुमानं संभवति। अनुमापकः यः हेतुः धूमादि वर्तते तदेव लिंगम उच्यते। यतो हि लीनम अर्थम पर्वते लीनम अर्थम स गमयति बोधयति अनुमापयति लिंगम। लिंगी साध्यम उच्यते। यथा पर्वतो वह्निमान् धूमात् यत्र लिंगम अस्ति धूमः लिंगी वर्तते वह्निः। तर्हि लिंगेन धूमेन लिंगिनः वह्नेः यद् ज्ञानं वर्तते तद् ज्ञानम् अनुमितिः उच्यते, अनुमानम् उच्यते। अतः महिमभट्टः उक्तवान् यदत्र सिंहोपलब्धिः लिंगम् अस्ति अनया भ्रमणाभावरूपस्य लिंगिनः साध्यस्य अनुमितिः भवति। किन्तु मम्मटेन एतत् खण्डितं यदत्र सिंहोपलब्धिः केनापि प्रमाणेन तत्र सिद्धा नास्ति। माने सिंहः तत्र केनापि प्रमाणेन सिद्धः नास्ति। किंच सिंहः यः वर्तते तस्य भ्रमणाभावेनैव नियतः निश्चितः संबंधः नास्ति। यतः सब साधारणः सः वर्तते, असाधारणः नास्ति। अतः अनुमितिः अनुमानं वा एतादृशात् हेतोः न भवति। यह हेतुः पक्षे सिद्धः नास्ति। यह हेतुः व्यभिचारी भवति तस्मात् अनुमितिः न भवति। किंतु व्यंजना संदिह्यमानादपि हेतोः
भवति। अत्र सिंहः अस्ति अथवा नास्ति इति यदा संदेहः वर्तते अतः संदिह्यमानः अपि यः वर्तते सिंहः तेन व्यञ्जनया भ्रमणाभावः तत्र ज्ञापयितुं शक्यते। न तु सिंहः यत्र अनुमापकः इति काव्य प्रकाशस्य प्रथमोल्लासे प्रतिपादितम्। एतेनापि किं सिद्ध्यति यद व्यञ्जकत्वं यत्र भवति तत्साधारणं भवति। साधारणः एव पदार्थः व्यञ्जकः भवति न तु असाधारणः। यस्य पदार्थस्य केनचित् एकेनैव सम्बन्धः यस्य हेतोः केनचित् एकेनैव पदार्थेन सम्बन्धः स तु अनुमापकः भवति, स तु लिंगं भवति। तज्जन्यं लिंगि ज्ञानं च अनुमितिः भवति। अनुमिति रूपा प्रमा तत्र भवति। किंतु भ्रमधार्मिकी इत्यत्र एवं किमपि वक्तुं न शक्यते। अतएव अग्रिमाः पंक्तयः सन्ति कि भ्रमधार्मिक इत्यादौ तथा तथैव तत्रैव तत्रैव काव्य प्रकाशे एव तेन तेन मम्मटेन काव्य प्रकाश कृता भमद्धम्मीय इत्यादौ लिंगज लिंगी ज्ञान रूपेण अनुमानेन लिंगात जातम साधनात् अनुमापकात् हेतोः जातम यत् लिंगजम यत् वर्तते लिंगी ज्ञानम साध्यस्य ज्ञानम। तो लिंगज लिंगी ज्ञानम एव वर्तते रूपम स्वरूपम यस्य तेन अनुमानेन लिंगज लिंगी ज्ञान रूपेण अनुमानेन व्यक्तिम गतार्थयतः व्यक्तिम व्यंजनाम अनुमितौ एव गतार्थयतः अंतर्भावयतः व्यक्ति विवेक कृतः। व्यक्ति विवेक नामकः यः ग्रन्थः वर्तते तस्य कृतः व्यक्ति विवेककारस्य महिमभट्टस्य मतं प्रत्याचक्षाणेन निरस्यता खण्डयता तेन काव्य प्रकाश कृता व्यभिचारित्वेन सिंहादि रूपस्य हेतोः व्यभिचारित्वेन गोदावरी तटादौ असिद्धत्वेन च केनापि प्रमाणेन असिद्धत्वेन च संदिह्यमानादपि संदेह विषयादपि लिंगात् व्यंजनम अभ्युपगतम। संदिह्यमानादपि लिंगात् व्यंजनम तत्र अभ्युपगतम स्वीकृतम। एवं काव्य प्रकाशकारः यदा व्यक्ति विवेककारस्य मतं प्रत्याचष्टे खण्डयति तदापि वदति यत् व्यञ्जकं साधारणम् एव भवति। एवं कंठतः एव तेन उक्तं यत् निशेषच्युत चन्दनम् इत्यादौ चन्दनच्यवनादीनि साधारणानि एव सन्ति। एतानि हि
संभोगजन्यानि अपि संभवन्ति स्नानजन्यानि अपि संभवन्ति। चन्दनच्यवनादिषु उपभोगजन्यतापि संभवति संभोगजन्यतापि संभवति। अतः चन्दनच्यवनादिभिः तत्र उपभोगस्य अनुमितिः वक्तुं न शक्यते। चन्दनच्यवनादीनाम् अनैकान्तिकत्वात्। एवमेव आनन्दवर्धनेनापि उक्तम्। तदेव उच्यते इत्थमेव च ध्वनिकृतापि। ध्वनिकृत वर्तते आनन्दवर्धना तेनापि प्रथमोद्योते उक्तं प्रतिपादितं। प्रथमोद्योते आनन्दवर्धनेनापि एतत् सूचितं यत् व्यञ्जकं साधारणम् अस्ति। अतएव भ्रमधार्मिके इत्यत्र सिंहसद्भावेन भ्रमणाभावः तत्र व्यङ्ग्यत्वेन उक्तः। सिंहज्ञानेन गोदावरी तटे जाता या वर्तते प्रमा बुद्धिः सा अनुमितिः अस्ति इति न वक्तुं शक्यते। अनुमेयः अस्ति भ्रमणाभावः इति वक्तुं न शक्यते। अपितु स व्यङ्ग्यः वर्तते इति प्रथमोद्योते सूचितं कि अत्र वाच्यः विधिरूपः अस्ति व्यङ्ग्यश्च निषेधरूपः वर्तते। एवं वाच्य व्यङ्ग्ययोः पार्थक्यं तत्र प्रतिपादितम्। अस्येव श्लोकस्य प्रसंगे लोचन व्याख्यायाम् अभिनवगुप्तेनापि गोदावरी तटे भ्रमणाभावस्य अनुमेयता निराकृता वर्तते। इत्थम् अप्पयजी दीक्षितस्य यद् व्याख्यानं वर्तते तत् प्राचीनानां ग्रन्थैः विरुद्धं वर्तते। प्राचीनमत विरुद्धं वर्तते। सर्वे प्राचीनाः आलंकारिकाः व्यञ्जक रूपं हेतुं साधारणम् एव मन्यन्ते। व्यञ्जकः स एव अर्थः भवति यस्मिन् एकजन्यता न भवति अनेकजन्यता भवति। अतएव स साधारणः भवति। यथा चन्दनच्यवनादौ स्नानजन्यतापि वर्तते उपभोगजन्यतापि वर्तते। उपभोगेनापि चन्दनच्यवनादयः सम्भवन्ति स्नानेनापि सम्भवन्ति। सिंहसद्भावेपि भीरुभ्रमणं कदाचित् सम्भवति कदाचित् न भवति। अग्रे उच्यते एवं च अनेन प्रकारेण व्यञ्जकानां साधारण्यं प्रतिपादयतां प्रामाणिकानां ग्रन्थैः सह असाधारण्यं प्रतिपादयतः तव ग्रन्थस्य विरोधः स्फुटः वर्तते। एते ये प्रामाणिकाः आचार्याः मम्मटादयः सन्ति ते व्यञ्जकानां साधारण्यं प्रतिपादयन्ति। व्यञ्जकेषु साधारणता भवति अनेकजन्यत्वात्। किन्तु
भवता अपैदीक्षितेन चन्दनच्यवनादिषु व्यञ्जकेषु असाधारण्यं प्रतिपादितम्। अतः त्वया प्रतिपादितस्य व्यञ्जकगतस्य असाधारण्यस्य प्राचीन प्रतिपादितेन असाधारण्येन विरोधः अस्ति। तत्तव ग्रन्थस्य विरोधः स्फुटः एव वर्तते। पुनः पंडितराजः अपैदीक्षितं पृच्छति। तुष्यतु दुर्जनः इति न्यायेन भवतु नाम तव मते असाधारणः अपि पदार्थः व्यञ्जकः। किन्तु अत्र त्वं पृच्छ्यसे यत् निशेषच्युत इति पद्ये अनेकानि अवान्तरवाक्यानि सन्ति। प्रधानवाक्यं तु वर्तते कि तस्य अधमस्य अन्तिकं त्वं न गता। एतत् प्रतिपाद्यस्यैव अर्थस्य साधनाय अवन्तरवाक्यानि तत्र सन्ति। यथा एकं वर्तते तव स्तनतटं निशेषच्युतचन्दनं वर्तते, नेत्रे दूरम् अनञ्जने स्तः, इयं तनुः पुलकिता वर्तते, अधरः निर्विष्टरागः वर्तते। एतानि वाक्यानि अवान्तरवाक्यानि अंगभूतानि वाक्यानि सन्ति। एभिः वाक्यैः प्रतिपादिताः चन्दनच्यवनादयः अर्थाः वाच्यदशायां द्वितीयाः नायिकान्तिकगमनस्य निषेधं साधयन्ति। तत्र पंडितराजेन प्रश्नः क्रियते यत् किंच यत् इदं निःशेषेत्याद्यवान्तरवाक्यार्थानां निःशेषच्युतचन्दनम् इत्यादीनि यानि अवान्तरवाक्यानि सन्ति तेषाम् अर्थानां वापि स्नान व्यावृत्ति द्वारेण व्यापि स्नानस्य निषेधस्य द्वारेण व्यङ्ग्यासाधारण्यं सम्पाद्यते। भवता उच्यते यत् व्यङ्ग्यः वर्तते यत्र उपभोगः तस्य व्यङ्ग्यस्य असाधारण्यं व्यङ्ग्यं प्रति असाधारण्यं येषां यत् प्रतिपाद्यते सम्पाद्यते तत् किमर्थम् इति पृच्छामः। किं भवान् व्यङ्ग्यस्य व्यञ्जनार्थं चन्दनच्यवनादिरूपाणाम् अवान्तरवाक्यार्थानां साधारण्यं प्रतिपाद्यते इति पृच्छामः। व्यङ्ग्यस्य व्यञ्जनार्थम् इति चेत् यदि भवान् वदति व्यङ्ग्यः यः वर्तते यत्र रमणाय तदन्तिकगमनरूपः अर्थः उपभोगः तस्य व्यञ्जनायै व्यञ्जनया बोधनाय
व्यंजकानाम असाधारण्यम भवता प्रतिपाद्यते इति चेत यदि एवं उच्यते तर्हि न वक्तव्यम। यतो हि व्यंजकगतम असाधारण्यम यत् भवति तत् व्यंजनायाः उपायः नास्ति। अर्थात व्यंजना असाधारणे अर्थे न भवति अपितु साधारणे अर्थे भवति। तो व्यंजकगता साधारण्यस्य व्यंजनानुपायत्वात् व्यंजनायाः अनुपायत्वात् मने उपायत्वाभावात् व्यंजकगतम असाधारण्यम व्यंजनायाः उपायः नास्ति व्यंजनायाः कारणं नास्ति। यत्र पदार्थे असाधारण्यम तत्र व्यंजकत्वम् इति न वक्तुं शक्यते अपितु यत्र साधारण्यम भवति तत्रैव व्यंजकत्वं भवति व्यंजना भवति। तदेव उच्यते औनिद्यं दोग्बल्लम इत्यादौ साधारणानामेव औनिद्यादीनां वक्त्रादि वैशिष्ट्यवशात् अर्थ विशेष व्यंजकतायाः अभ्युपगते। एका गाथा वर्तते प्राकृत गाथा यस्याः संस्कृतच्छाया अस्ति औनिद्र्यं दौर्बल्यं चिन्तालसत्वं सनिःश्वसितं मम मंदभागिन्याः कृते सखी त्वामपि परिभवति। अत्र काचन नायिका तां सखीं प्रति कथयति। या सखी नायिकायाः एव वल्लभं नायकं कामयते ना अथवा नायकम एव उपभुक्तवती। अतः तां सखीं प्रति कथयति कि हे सखी मम मंदभागिन्याः कृते मम भाग्यहीनायाः कृते औनिद्र्यं उन्निद्रता निद्रायाः अभावः दौर्बल्यं दुर्बलता चिंता अलसत्वं आलस्यं निःश्वसितं निःश्वासः च त्वामपि परिभवति। यथा अहं तेन नायकेन वियुक्ता सती वियोगवशात् दुःखवशात् रात्रौ निद्रां न लभे मम दाम्पत्य जीवने किं भविष्यति इति चिन्तामयी भवति। आलस्यं वर्तते मयि एवं दीर्घः निःश्वासः अस्ति। तथैव त्वयि अपि निद्रायाः अभावः अस्ति। त्वमपि दुर्बला जाता त्वयि अपि चिंता वर्तते त्वयि अपि आलस्यं वर्तते। कस्मात् कस्य कृते तो मम मंदभागिन्या कृते त्वं मम हितैषिणी असि। अतः यथा अहं निद्राभावादि अनुभवामि तथैव त्वमपि अनुभवसि इति
वाच्य दशा वर्तते। वाच्यावस्थायां सा नायिका तां सखीं कथयति, यथा अहम दुःखिता तथा त्वमपि दुःखिता, तव दुःखस्य कारणम् अहम एव अस्मि। मम मंदभागिन्याः कृते उन्निद्रतादयः त्वामपि बाधन्ते, त्वामपि परिभवन्ति। एवं वाच्यार्थे निष्पन्ने सति यदा प्रसंगः ज्ञायते, प्रकरणं ज्ञायते, अत्र या दूती वर्तते तस्याः चारित्रिकं वैशिष्ट्यं यदा ज्ञायते, सखी या वर्तते तस्याः चरित्रं यदा ज्ञायते कि एषा तु असती वर्तते। एवं च प्रकरणम् अपि ज्ञायते कि एषा सखी नायिकायाः नायकम् एव उपभुज्य आगता, अतएव तत्र निद्राभाव वर्तते, चिंता वर्तते, एवं च आलस्यं शरीरे अस्ति। सुरतः क्रीडावशात् दीर्घाः श्वासाः निसरन्ति, तदा प्रकरणवशात् ज्ञायते यत् एते औनिद्र्यादयः त्वां न बाधन्ते, अपितु त्वं मम नायकम् उपभुज्य आगता, त्वं अत्र हृष्टा असि इति नायिकायाः उपालम्भः अत्र प्रतिपाद्यते। औनिद्र्यादयः निद्राभावादयः संभोगे नापि संभवन्ति, कि आरात्रि संभोगः कृतः अतः निद्रा विच्छिन्ना, दुर्बलता शरीरे जाता। एवं च वियोगादपि दुःखादपि भवन्ति, सखीं प्रति दुःखं वर्तते, अतः दुःखवशादपि सखी विषयक शोकवशादपि एते भवन्ति। अत्र औनिद्र्यादीनां सम्बन्धः संभोगेनापि वर्तते, एवं कारणान्तरेण नायिका विषयक शोकेनापि अस्ति। अत्र बोद्धव्या या वर्तते सखी नायिका यां प्रबोधयति, सा तस्यां नायिकायाम् उन्निद्रत्वादयः सन्ति, निद्राभावादयः सन्ति। तो बोधनीयायां सख्यां निद्राभावादयः ये सन्ति, तेषु संभोगजन्यतापि वर्तते, एवं नायिकाम् उद्दिश्य यः वर्तते शोकः दुःखं तज्जन्यतापि वर्तते। संभोगजन्यतापि अस्ति, कारणान्तरजन्यतापि तत्र वर्तते। अतः औनिद्र्याभिः दिभिः बोधनीयायां सख्यां नायक संभोगः अत्र व्यज्यते। औनिद्र्यादीनां सम्बन्धः केवलेन संभोगेनैव नास्ति। अत्र औनिद्र्यादिषु साधारणेषु एव व्यञ्जकता स्वीकृता वर्तते कि त्वं मम नायकम् उपभुज्य आगता इति व्यङ्ग्यार्थः यः वर्तते। तो उपभोगजन्यतापि अस्ति। अतः नायिकायां
ज्ञायमानैः निद्राभाव दुर्बलत्वादिभिः संभोगः अनुमातुं न शक्यते, अनुमेयः स नास्ति, अपितु स व्यंग्य वर्तते। यतो हि निद्राभावादयः साधारणाः सन्ति, तेषु संभोगजन्यतापि वर्तते, कारणान्तरजन्यतापि वर्तते। नायिकामुद्दिश्य जायमानः शोकः तेनापि जन्यता वर्तते। तदेव उच्यते औनित्यम् इत्यादौ साधारणानामेव औनित्यादीनां वक्त्रादि वैशिष्ट्यवशात् वक्त्री नायिका वर्तते, सा विरहिणी वर्तते, नायकेन वियुक्ता वर्तते। अतः वक्त्र्याः नायिकायाः अपि यदा वैशिष्ट्यं ज्ञायते सहृदयैः कि एषा तु नायकेन चिरं परित्यक्ता वर्तते, तद्वियोगे दूयमाना अस्ति, दुःखिता अस्ति इति वक्त्र्याः नायिकायाः वैशिष्ट्यं ज्ञायते। एवं बोद्धव्यायाः बोधनीयायाः अपि सख्याः यदा वैशिष्ट्यं ज्ञायते, प्रकरणं ज्ञायते, तदा वक्त्रादि वैशिष्ट्यवशात् अर्थ विशेष व्यंजकतायाः अभ्युपगतेः स्वीकृतेः अर्थ विशेषस्य व्यंजकता संभोग रूपा अत्र अर्थ विशेषः वर्तते, तस्य व्यंजकता साधारणेषु एव औनिद्र्यादिषु अभ्युपगता अस्ति, स्वीकृता अस्ति आलंकारिकैः। अतः व्यंजकानां साधारण्यम् एव स्वीकरणीयं सकलालंकारिक सम्मतत्वात्। प्राचीन सिद्धांति काव्यशास्त्रज्ञ प्रतिपादितत्वात्। अत्र असाधारण्यं यत् वर्तते तदेव तु व्याप्तिः उच्यते। यथा धूमस्य संबंधः वह्निना एव वर्तते, नान्येन। अतः धूमे असाधारण्यम् अस्ति, धूमे ही वह्निजन्यताय वह्नेः एव जन्यताय अस्ति, वह्निजन्यः एव धूमः, न कारणान्तरजन्यः। अतः वह्निना एव तस्य संबंधः वर्तते, अतः धूमे असाधारण्यं वर्तते। वह्निं विना धूमः न भवति। अतः धूमस्य वह्निना अविनाभावः वर्तते, तो अविनाभावः असाधारण्यं व्याप्तिश्च इति पर्यायाः सन्ति। तो साधनगतम् असाधारण्यम् उच्यताम्, अविनाभावः उच्यताम्, अथवा व्याप्तिः। तो पदार्थगतम् असाधारण्यम् अनुमितेः अनुकूलं भवति, व्याप्तिः ही अनुमितेः कारणम् अस्ति, अनुमितेः जनकं भवति, जनिका भवति। किंतु व्यंजनायाः सा प्रतिकूला वर्तते। व्यक्तेः, व्यक्ति शब्दः व्यंजनां बोधयति, तो व्यक्तेः प्रतिकूलं भवति असाधारण्यम्। तदेव उच्यते प्रत्युत व्यंजक गतम् असाधारण्यम्
तो प्रत्युत असाधारण्यस्य व्याप्त्य पर पर्यायस्य व्याप्ति ही वर्तते अपरः अन्यः पर्यायः यस्य तस्य व्याप्ति शब्दबोध्यस्य असाधारण्यस्य अनुमानानुकूलतया अनुमानस्य अनुकूलतया जनकतया और व्यक्ति प्रतिकूलत्वाच्च व्यक्तेः प्रतिकूलत्वात् व्यंजकगतम असाधारण्यम व्याप्ति नामकम वर्तते तस्य असाधारण्यस्य अनुमानानुकूलत्वेन व्यक्ति प्रतिकूलत्वम अस्ति व्यक्तेः उल्लासस्य कारणं नास्ति यतो हि व्यक्तिः व्यंजकत्वम अथवा व्यंजना तत्रैव संभवति यत्र असाधारण्यं भवति अर्थे। तो चंदनच्यवनादिषु अर्थेषु यदि संभोग मात्र जन्यता भवता प्रतिपाद्यते तदा तत्र व्यंजकत्वं न संभवति और यदा चंदनच्यवनादयः व्यंजका न भवेयुः तदा तत्र नायिकांतिक गमन रूपः यः अर्थः व्यंग्यः वर्तते रमण प्रयोजनकः यः नायकांतिक गमन रूपः दूतीकर्तृकः यः वर्तते अर्थः सोऽर्थः असाधारणैः चंदनच्यवनादिभिः अनुमेयः स्यात् न तु व्यंग्यः। किंतु भवता तु चित्रमीमांसायां तदंतिक गमन रूपस्य अर्थस्य रमणार्थं नायकांतिक गमन रूपस्य अर्थस्य व्यंग्यत्वं प्रतिपादितं कि व्यंग्यः स अर्थः वर्तते स प्रधानभूतः वाच्यात् अस्ति अतः तत्र ध्वनि काव्यं वर्तते इति भवता प्रतिपादितम्। किंतु यदा रमण प्रयोजनकः तदंतिक गमन रूपः अर्थः व्यंग्यः एव न स्यात् तदा कुतः तत्र ध्वनित्वस्य संभावना यतो हि भवदुक्तरीत्या चंदनच्यवनादिभिः असाधारणैः तदंतिक गमन रूपे रूपे अर्थे अनुमेयता एव भवति अनुमेयः एव स भवति। तो प्रत्युता साधारण्यस्य व्याप्त्यपर पर्यायस्य अनुमानानुकूलतया व्यक्ति प्रतिकूलत्वाच्च इति उक्तम्। पुनः अग्रे पंडितराजेन खंड्यते भवता व्याख्याने उक्तम् यत स्तनयोः तटेव उपरि एव चंदनच्युतिः अस्ति अतः सा चंदनच्युतिः संभोगमात्रजन्या अस्ति। यदि स्नानजन्या भवेत् तर्हि स्तनयोः उपरि भागे एव न भवेत् चंदनच्युतिः अन्यत्रापि भवेत्। एवं नेत्रयोः अंजनस्य सर्वथा राहित्यं तत्रापि नेत्रयोः प्रान्तभागे एव अंजनराहित्यं प्रतिपादितं तत्तु स्नानजन्यं न संभवति अपितु संभोगजन्यमेव वर्तते। अधरे एव रागः निर्मृष्टः प्रोञ्छितः
तर्हि अधर इति पद प्रयोगेन पानकृतः एव वर्तते अधरे रागस्य अभावः न तो स्नानकृतः। एवं तत्र ये जे वाक्यार्थाः सन्ति तत्र तटघटितत्वं वर्तते, दूरपदार्थघटितत्वं दूरम् अनंजने इति उक्तम्। तो अवान्तर वाक्यार्थाः ये सन्ति यद्यपि ते तटादिभिः घटिताः सन्ति तथापि तटादि घटितानामपि अवान्तर वाक्यार्थानाम् असाधारण्यम नास्ति इति पंडितराजः अग्रे प्रतिपादयति। अथ तटादि घटितत्वेपि न निशेषेत्यादि वाक्यार्थानाम् असाधारण्यम। यद्यपि चंदनच्युतिः तन तट विशिष्टा वर्तते, तन तटाधिकरणिका एव चंदनच्युतिः अस्ति। स्तन तटे एव चंदनच्यवनम् एवं चंदनच्यवनम् तट पदार्थ घटितं वर्तते, तटेन संबद्धं वर्तते। तथापि तत्र साधारण्यं नास्ति। स्तन तटे चंदनच्युतिः केवलेन संभोगेनैव न संभवति, यतो हि जलेन आर्द्रम यत् वर्तते वस्त्रम, तेन वस्त्रेण यदि तटभागे एव चंदनं प्रोच्यते तदापि चंदनच्युति भवति। जलार्द्रेण वस्त्रेणापि तत्र तटे एव चंदनच्युति संभवति। इत्थं स्तनतटाधिकरणके चंदनच्यवने केवल संभोगजन्यत्वं नास्ति, अपितु जलार्द्र वस्त्रजन्यत्वम् अपि संभवति, जलार्द्र वस्त्रकरणकत्वम् अपि संभवति। तदेव उच्यते मूले सलिलार्द्र वसन करणक प्रोंछनादिनापि तत्संभवात्। सलिलेन जलेन आर्द्रम यत् वर्तते वसनं वस्त्रम, तद् वस्त्रम एव वर्तते करणम यस्य, तत् सलिलार्द्र वसन करणकम यत् वर्तते प्रोंछनम, तदादिनापि तत्संभवात् तस्य स्तन तट विशिष्ट चंदनच्यवनादेः संभवात्। स्तन तटादि विशिष्टस्य चंदनच्यवनादेः संभवात्। सलिलार्द्र वसनेन वस्त्रेण यदा प्रोंछनं भवति तत्तेन प्रोंछनेनापि भवति। इत्थं स्तनतटाधिकरणके चंदनच्यवने सलिलार्द्र वसन करणक प्रोंछनजन्यत्वम् अपि तत्र वर्तते।
न तो संभोग मात्र जन्यत्वम अस्ति। अतः व्यंजकानां साधारण्यात् भवता व्यंजकानाम् असाधारण्यम् अत्र किमर्थं प्रतिपादितम्? तटादि घटिताः ये वाक्यार्थाः सन्ति चन्दनच्यवनादयः ते अत्र साधारणाः एव सन्ति, असाधारणाः न सन्ति। यदि अप्पै दीक्षितः कथयेत् एवमस्तु मया तथा तु व्याख्यातम् किन्तु भवतैव उच्यते अतः मयापि स्वीक्रियते यत् तटादि घटितत्वेपि निःशेषेत्यादीनां वाक्यार्थानां साधारण्यम् अस्ति। तर्हि स्नानस्य व्यावर्तनं भवता किमर्थं कृतम्? अथ तटादि घटितत्वेपि न निःशेषेत्यादि वाक्यार्थानाम् असाधारण्यम् सलिलार्थ वसन करण प्रोञ्छनाद्यादीनापि तत्संभवात् इति चेत् यदि भवतः अप्पै दीक्षितस्यापि यत्र मतं वर्तते यत् यद्यपि तटादि घटिताः यत्र चन्दनच्यवनादयः वाक्यार्थाः सन्ति अतः साधारण्यं वर्तते तेषु, अतः व्यंजकत्वं तत्र भवति, ध्वनिः भवति। तर्हि वापि स्नानात् आवापि स्नानस्य निषेधः भवता किमर्थं क्रियते? व्याख्याने कि वापि स्नानजन्यता अत्र नास्ति। तर्हि वापि स्नानव्यावर्तनेन कः पुरुषार्थः सिद्धः? धर्मः, अर्थः, कामः, मोक्षः वा सिद्धः? अग्रे अतएव उच्यते एकत्र अनैकान्तिकत्वस्यैव बहुस्वनैकान्तिकतायाः अपि ज्ञातायाः अनुमिति प्रतिकूलत्वात् व्यक्त्य प्रतिकूलत्वाच्च। अस्याः पंक्तेः अर्थः वर्तते एकत्र अनैकान्तिकत्वम् असाधारण्यं यदस्ति तत् असाधारण्यम् एकत्र एकस्मिन् स्थले यत् अनैकान्तिकत्वम् अर्थात् साधारण्यं यत् वर्तते तत् साधारण्यं यथा व्यक्तेः प्रतिकूलं भवति अनुमितेश्च अनुकूलं भवति तथैव बहुषु अर्थेषु अपि यदि अनैकान्तिकता ज्ञायते तसापि अनैकान्तिकता अनुमितेः प्रतिकूला भवति व्यक्तेश्च अनुकूला भवति। अभिप्रायः वर्तते यत् कस्यचन हेतोः एकेन व्यभिचारः भवेत् अथवा बहुभिः व्यभिचारः भवेत्। स व्यभिचारः अनैकान्तिकता व्यक्तेः अनुकूला भवति। यतो हि यत्र पदार्थे अनैकान्तिकता
एकेनैव असंबद्धता भवति तत्रैव व्यक्तिः समुल्लसति, व्यञ्जना समुल्लसति। एवं अद्य एतावदेव भवतु, पुनः अग्रे प्रकरणान्तरं तत्र वर्तते।